दोर्भिर्युक्ता चितद्भिस्फटिकमणिमयी मक्षमालां दधाना हस्तेनेकेन पद्मं स्थितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। वेदमयीं नादमयीं बिन्दुमयीं यंत्रमयीं तंत्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं नमः सभायै। सर्वेभ्यः स्वागतम्। तत्र संस्कृत परिषदः उद्देश्यत्रयान्तर्गतत्वेन विभिन्न विषयेषु एवं स्वल्पकालिक कार्यक्रमाः अंशकालिक कार्यक्रमाः वर्गाः प्रचाल्यन्ते। तस्यां परम्परायाम् इदानीं भारतीय विज्ञान परंपरा एवं भारतीय विज्ञान शास्त्र विषयेषु इयं कार्य 10 दिन व्यापिनी इयं कार्यशाला आयोज्यते। अत्र अस्यां कार्यशालायां तत्र आभासीय पटले तत्र उपस्थितेभ्यः विभिन्न राज्येभ्यः विभिन्न प्रदेशेभ्यः उपस्थितेभ्यः सर्वेभ्यः भवद्भ्यः अहं संस्कृत परिषत् पक्षतः स्वागतं व्याहरामि। अत्र बहवः ज्येष्ठाः अपि सन्ति, तेभ्यः अपि सर्वेभ्यः प्रणामाः, स्वागतम्। अद्यतन वक्तारः सन्ति अस्माकं संस्कृत परिषदः निदेशकवर्याः, केन्द्रीय साहित्य अकादमी पुरस्कृताः, मधुरकवि इत्यादि बिरुदबाजाः सन्ति आचार्य पिन्ना मधुसूदन महोदयाः, तेभ्यः अहं स्वागतं व्याहरामि। एवं अस्याः इयं तत्र कार्यशालायाः विषये किञ्चित् तत्र अस्य कार्यशालायाः स्वरूपं किञ्चित् वक्तुं प्रयत्नं करिष्ये। तत्र इयं कार्यशाला 10 दिन व्यापिनी भवति। तत्र अद्यतन दिनादारभ्य पंचमदिनापर्यन्तं जुलै पंचमदिनाङ्कपर्यन्तं शाला तत्र विभिन्न शास्त्रविषयाः अत्र अध्याप्यन्ते। शास्त्रपद्धतिः तन्त्रयुक्तयः, वेदान्तषट्कं, काश्मीरदर्शनं, संस्कृते विज्ञानं, आयुर्वेद जीवनसूत्रं, न्यायदर्शन परिचयः, धनुर्विद्या विलासः, वृक्षायुर्वेदः, मृगपक्षिशास्त्रं, संस्कृत संगणक भाषाशास्त्रम् इत्यादि एतान् विषयान् अधिकृत्य तत्र व्याख्यानानि भविष्यन्ति। व्याख्यानस्य कालावधिः भवति 45 निमेषाः। अनन्तरं चर्चासत्रम्, इतोपि तत्र एकेपि प्रश्नाः सन्ति चेत् तेषां प्रश्नानां तत्र समाधानम् इत्यादि चर्चासत्रं भवति। एवम् अत्र कार्यक्रमस्य अस्य स्वरूपं भवति। तत्र अस्माकं भारतीय वाङ्मये 14 विद्यास्थानानि एवं 14 विद्यास्थानानि अस्माकं ऋषिभिः प्रोक्तानि सन्ति। अंगानि वेदाश्चत्वारः, मीमांसा न्यायविस्तरः, धर्मशास्त्रं पुराणन्तु विद्या ह्येता 14। आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः, अर्थशास्त्रन्तु विज्ञेयं विद्या ह्यष्टदशैव तु इत्येवं प्रकारेण ऋग्यजुस्सामाधर्मण 4 वेदाः, शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं कल्पमिति 6 अङ्गानि। अंगानि वेदाश्चत्वारः। मीमांसा दर्शनं, मीमांसा शब्देन पूर्वमीमांसा उत्तरमीमांसा इति मीमांसा द्वयं तत्र स्वीक्रियते। न्यायविस्तरः न्यायदर्शनम्, आयुर्वेदः, धनुर्वेदः, गान्धर्ववेदः, अर्थशास्त्रम्, एते आहत्य 18 विद्याः इति तत्र गणिताः तत्र संरक्षिताः वर्तन्ते। एवं एतासां विद्यानाम् अध्ययन अध्यापन
तत्र अध्ययन अध्यापने तत्र पूर्वमासन् इदानीमपि सन्ति। तत्र गुरुकुलेषु विभिन्नविश्वविद्यालयेषु एवं प्रकारेण तत्र ते च विषयाः इदानीमपि अध्याप्यन्ते। अध्ययनं तेषां विषयाणाम् अध्ययनं क्रियते। एवम् अस्माकम् इदानीं विज्ञानं तो हि मोक्षे दीर्ज्ञानमन्यत्र विज्ञानं शिल्पशास्त्रयोः इत्यनया रीत्या विज्ञानमिति शब्देन विभिन्नशास्त्रविषयाः अत्र सङ्गृह्यन्ते। एवं प्रकारेण अस्माकं संस्कृतवाङ्मये सर्वविधविज्ञानं, यतोहि संस्कृते सर्वं प्रतिष्ठितं वर्तते, सर्वविधशास्त्रविषयाः अत्र लभ्यन्ते। ते च विषयाः कथं सन्ति, तेषां स्वरूपं किम् इत्यादि विषयाणां ज्ञानं प्रचारयितुं प्रसारयितुम् इयं कार्यशाला प्रवर्तते। अतः भवतां सर्वेषामपि पुनः एकवारं स्वागतं ब्रवीमि। तत्र नाम अत्यन्त त्वरितया कालेन अस्याः कार्यशालायाः तत्र यतोहि नाम निर्माणम् अभवत्। अतः भवन्तः सर्वेपि कृपया सर्वे सहकुर्वन्तु। यतोहि सर्वे मिलित्वा कार्यशालामिमां तत्र सफलतां कर्तुं प्रयत्नं कुर्मः। आदौ अस्माकं निदेशकवर्यान् आचार्य पिन्ना मधुसूदन महोदयान् सविनयं प्रार्थये व्याख्यानस्य आरम्भं कुर्वन्तु इति। महोदय भवतां म्यूट् अस्ति महोदय। नमो नमः, सुप्रभातम्। अद्यतन विशिष्टस्य अभ्यासक्रमस्य अस्यां कक्षायाम् उपस्थितानां भवतां सर्वेषां स्वागतं करोमि। अस्माकं भारतीयविज्ञानपरम्परायाः मूलं, विस्तारः, महत्त्वम् इत्यादि सर्वमपि अभिज्ञातुं वयम् उपस्थिताः। संस्कृतपरिषत् पक्षतः आयोज्यमानस्य अस्य अभ्यासक्रमस्य स्वरूपमिदं यत् एतद्द्वारा वयं सर्वेपि अस्माकं भारतदेशस्य प्रतिष्ठा या वर्तते विज्ञानम् इति, तत्र कियद् योगदानं, कीदृशं योगदानं जातं, कस्मिन् कस्मिन् क्षेत्रे अस्माकं पूर्वजाः महत् तपः आचर्य अस्मभ्यं महद् विज्ञानं प्रदत्तवन्तः, एतत् सर्वं 10 दिनात्मके अभ्यासक्रमे क्रमशः वयं अवलोकिष्यामहे। अद्य प्रथमः वर्गः इव प्रथमा कक्षा। किञ्चित् प्रास्ताविकम् अथवा भूमिकां रचयितुं वक्तुमिच्छामि। यदत्र भारतदेशस्य विभिन्नप्रदेशेभ्यः सन्ति ज्ञानार्थिनः, तेन कारणेन संस्कृतम् अधिकप्रमाणेन भविष्यति। तेलुगु भाषया अन्ते वयं किञ्चित् सल्लापं कुर्मः अवश्यमेव, यतः प्रान्तीयभाषा इति कारणेन, परन्तु अधिकं प्रमाणं संस्कृतस्य कृते। तेन प्रमाणेनैव वयं विषयम् उपस्थापयिष्यामः। अद्यतन विषयः काश्मीरशैवदर्शनम् इति। काश्मीरशैवदर्शनम्। प्रतिदिनम् एकः विषयः संस्पृष्टो भवति। तत्र तस्य विषयस्य ये महान्तः अंशाः भवन्ति, यथा तत्सम्बद्धाः, तत् अनुषक्ताः ये विषयाः भवन्ति, तान् वयं क्रमशः अवगच्छामः। अत्र काश्मीरदर्शनम् इति अद्यतन कक्षायाः विषयः। दर्शनं
इत्यस्य अर्थः दृष्टिः। अस्माकं सर्वेषामपि काचन दृष्टिर्भवति। सर्वत्र सर्वेषां कर्मकराणाम् अधिकारिणां सर्वेषामपि मानवानां काचन दृष्टिर्भवति। तया दृष्ट्या वयं जगत् पश्यामः। तेन किं भवति? अस्माकं जीवनं, जीवनस्य फलम्, अन्तिमतत्त्वम् इत्यादि सर्वमपि तया दृष्ट्या वयं पश्यामः इति स्पष्टम्। तदेव दर्शनम्। अस्माकं पूर्वजाः तपः कृतवन्तः, अर्थात् आजीवनं किमपि एकं तत्त्वं ग्रहीतुं ते प्रयत्नं कृतवन्तः। तस्मिन् प्रयत्ने ते किञ्चन दर्शनं प्राप्तवन्तः। एतदेवम्, एतदेवम्, एतत् परमसत्यम्, एतत् मम जीवनं, जीवस्य स्वरूपम् एतत्, प्रमाणस्वरूपम् एतत्, तत्त्वानि एतावन्ति इति एतेन क्रमेण अस्माकं पूर्वजाः भारतदेशे तान् विषयान् सम्यक् बुद्ध्वा अस्मभ्यं दत्तवन्तः। अतः दर्शनं नाम तस्य प्रदेशस्य बौद्धिकविकासः, कथं ते चिन्तनं कृतवन्तः इति। काश्मीरेषु दर्शनं नास्ति इति न। इदानीन्तनकाश्मीरं तदानीन्तनकाश्मीरमिति भिन्नम्। अतः काश्मीरप्रदेशे अपि दर्शनम् आसीत्। बहवो न जानन्ति। बहूनां चिन्तनं भवति वस्तुतः काश्मीरप्रदेशे किम् आसीत् इति। परन्तु वयं पश्यामः, आदितः काश्मीरप्रदेशे साहित्यशास्त्रं, तन्त्रशास्त्रं, दर्शनशास्त्रं, व्याकरणशास्त्रम् इति एतानि सर्वाण्यपि शास्त्राणि विकसितानि अभवन्। अतः काश्मीरप्रदेशे ते किं चिन्तितवन्तः? तेषां दृष्ट्या परमतत्त्वं किम्? तेषां दृष्ट्या जीवनस्य सार्थकता कस्मिन् विषये भवति इति एतत् सर्वम् अस्माभिः एतन्माध्यमेन अवगन्तव्यम्। इदानीम् अत्र किं किं बोध्यते अथवा किं किम् अस्माभिः पाठ्यते इत्युक्ते, प्रथमं तावत् काश्मीरशैवदर्शनस्य इतिहासः, परम्परा, तस्यां परम्परायां प्रसिद्धानाम् आचार्याणां नामानि, तेषां प्रमुखग्रन्थाः, एतावत्पर्यन्तं तस्य भूमिका। तदनन्तरं सम्पूर्णविश्वस्य स्वरूपं ते कथं बोधयन्ति? सृष्टिं वदन्ति न वा? प्रलयं स्वीकुर्वन्ति न वा? अत्र इवल्यूशन्, क्रियेशन् इति एकः अंशः। तद्विषये वयं पश्यामः। सम्पूर्णस्य विश्वस्य, यथा अरिस्टाटिल् वदति, कैटगरीस् इति एकः ग्रन्थः अरिस्टाटिल् महोदयस्य, तस्मिन् ग्रन्थे सः वदति, अन्येपि तथा स्वीकृतवन्तः, यत् सम्पूर्णस्य विश्वस्य कति विभागेषु विभजनं कर्तुं शक्यते। नैयायिकाः 16 इति वदन्ति, वैशेषिकाः 7 इति वदन्ति, सांख्याः 24 इति वदन्ति। काश्मीरशैवदर्शने तत्त्वानि 36 इति, तत् वयं पश्यामः। पुनः शिव, सदाशिव इति नामद्वयम् आगच्छति तस्यां पङ्क्तौ। 36 तत्त्वेषु शिवः, सदाशिवः इत्यपि आगच्छति। तर्हि तयोः भेदः कः? सदाशिवः कः, शिवः कः, ईश्वरः कः? तत्र कश्चन भेदो अस्ति न वा इति अस्माभिः द्रष्टुं शक्यते। तथा शिवतत्त्वं किमस्ति? वयं यत् जानीमः शिवः अयम् इति, परन्तु काश्मीरशैवदार्शनिकाः शिवं कं दृष्टवन्तः? शिवतत्त्वम् इति किं बोधयितुम् इच्छन्ति? तद् अब्स्ट्राक्ट् वा? तत् कथमस्ति? तद् ह्यूमन् फार्म् स्वीकर्तुं शक्नोति वा?
एतत् सर्वं पश्यामः। तथा शिवतत्त्वं स्वरूपेण किमस्ति? तत् पारमार्थिकं तत्त्वं शिवतत्त्वं। तदेव अनुत्तरम् इति वदन्ति, परमशिव इति वदन्ति। तस्य स्वरूपं वयं पश्यामः। सर्वेपि जानन्ति शिवः शक्तिः इति द्वयं सह गच्छति। अत एव सौन्दर्यलहरी प्रथमश्लोकेऽपि शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि इति श्लोके शिव शक्ति इति द्वयं दर्शितम् अविनाभावसम्बन्धेन। तदपि वयं द्रक्ष्यामः। अन्ततो गत्वा शिवं प्राप्तुम् उपायः कः? केन उपायेन वयं शिवं प्राप्तुं शक्नुमः इति क्रमेण एतान् अंशान् वयं पश्यामः। अत्र प्रथमः अंशः तावत् हिस्टरी ऑफ काश्मीर शैविजम् इति। अत्र इतिहासे लभ्यते यत् वसुगुप्तः इति कश्चन आचार्यः आदौ एका विचित्र कथा वर्तते। काश्मीरेषु वसुगुप्त आचार्यः अलौकिकरूपेण शिवसूत्राणि प्राप्तवान् इति। शिवसूत्राणि इति काश्मीरशैवदर्शनस्य सूत्राणि कति भवन्ति? प्रसिद्धपुस्तके सप्तसप्ततिः अर्थात् 77 भवन्ति। कुत्रचित् 78 इति सूत्राणि लभ्यन्ते। सूत्रमिति एका लघु सेण्टेन्स्। शिवसूत्राणि बहु संक्षिप्त सूत्राणि भवन्ति। यथा चैतन्यम् आत्मा, गुरुरुपायः, ज्ञानं बन्धः, उद्यमो भैरवः इति एवं सूत्राणि भवन्ति। तर्हि शिवसूत्रेषु वसुगुप्ताचार्यः साक्षात् परमेश्वरात् यत् प्राप्तवान् तत् निक्षिप्य दत्तवान्। शिवसूत्राणि इति काश्मीरशैवदर्शनस्य प्रमुख ग्रन्थस्य नाम। सः काश्मीरेषु शैवदर्शनदृष्ट्या दीक्षा, शक्तिपातः इति कथं भवति इति सर्वं शिवसूत्रेषु स्थूलरूपेण दर्शितवान्। यथा एकः स्वस्थितेः उत्तमस्थितिं प्राप्तुं कं प्रयत्नं कर्तुं शक्नोति, केन प्रयत्नेन सः शिवत्वं प्राप्नुयात्, तत्र योगस्य भूमिका का इति एतत् सर्वं शिवसूत्रेषु सम्यक् लभ्यते। इंग्लिश भाषायामपि अनुवादो अस्ति। तदनन्तरं महान् आचार्यः यस्य कारणेन इदानीमपि काश्मीरशैवदर्शनं जीवति, सुरक्षितं तिष्ठति, सः आचार्यवर्यः महामाहेश्वराचार्यः राजानकः अभिनवगुप्ताचार्यः। अभिनवगुप्ताचार्याणाम् इदमेकं चित्रं प्रसिद्धमस्ति। ते आजन्म ब्रह्मचारिणः। ते योगिनी गणं परितः स्थापयित्वा योगिनी गणे स्थित्वा वीणां वादयन् तत्त्वं बोधितवान् इति श्रूयते। अतः अस्य आचार्यवर्यस्य महत् स्थानमस्ति काश्मीरशैवदर्शने। यदि काश्मीरशैवम् इति वदन्ति अभिनवगुप्तः इति आगच्छत्येव। यथा मेघदूतम् इत्युक्ते कालिदासः इति आगच्छति, तथा। विचित्रं नाम अयम् आचार्यवर्यः सर्वाणि तन्त्रविधानानि अर्थात् सर्वान् तन्त्रप्रकारान् सम्यक् अधीत्य तान् सर्वानपि क्रोडीकृत्य तन्त्रालोकं रचितवान्। तन्त्रालोकः इति एकः महान् ग्रन्थः 12 भागेषु लभ्यते। तत्र 800,500 सूत्राणि अर्थात् अष्टाध्यायी, पाणिनि अष्टाध्यायी अपेक्षयापि
एकसहस्रसूत्राणि वा अष्टादशशतसूत्राणि अधिकानि। तावान् महान् उद्ग्रन्थः तन्त्रालोकः इति। तत्र 12 भागाः सन्ति। तत्र किं कृतवान्? काश्मीरशैवदर्शनानुसारं यः शिवदीक्षां स्वीकर्तुम् इच्छति तस्य योग्यता का, सः अग्रे गच्छति चेत् तस्य दशाः काः भवन्ति। मन्त्रेश्वरः, मन्त्रमाहेश्वरः, सकलः, विज्ञानाकलः, अकलः इति एवं दशाः, सप्तदशाः सन्ति। तथा एकैकः स्वजीवने योगाभ्यासं कृत्वा, तदपि दीक्षां प्राप्य योगाभ्यासं कृत्वा अग्रे अग्रे गच्छति चेत् सप्तदशाः उल्लङ्घ्य गच्छति सः, तदा सः अन्ते सदाशिव समो भवति इति तन्त्रालोके विस्तृतरीत्या विषयः प्रतिपादितः। अपरः महान् ग्रन्थः आचार्यवर्यस्य अभिनवभारती इति। अभिनवभारती इति नाट्यशास्त्रस्य भाष्यम्। तत्र नाट्यशास्त्रगतान् बहून् मुख्यान् विषयान् बोधितवान्। तथा अलङ्कारशास्त्रे अर्थात् ध्वनि संप्रदाये ध्वन्यालोकलोचनम् इति एकः ग्रन्थः। तथा प्रत्यभिज्ञादर्शने ईश्वरप्रत्यभिज्ञाविवृति, ईश्वरप्रत्यभिज्ञाविवृतिविमर्शनी, तन्त्रालोकस्य कण्डेन्स्ड् संक्षिप्त स्वरूपं तन्त्रसारः इति एते प्रमुखग्रन्थाः। इतरेपि सन्ति महान्तः ग्रन्थाः, परन्तु एते यदि ज्ञाताः तर्हि अत्र काश्मीरशैवदर्शनस्य समग्रं स्वरूपं बोद्धुं शक्यते। इदानीं पश्यन्तु, वस्तुतः तन्त्रशास्त्रम् इति काश्मीरशैवदर्शनस्य मुख्यं स्रोतः, दट् इस् मेजर् सोर्स्। तन्त्रशास्त्रे एवं स्वीक्रियते, परमशिवस्य 5 मुखानि भवन्ति। परमशिवस्य 5 शक्तयः एव 5 मुखानि। एकैकस्मात् मुखात् एकैक तन्त्रविधानम् आगतम्। अत्र तदेव बोधयितुं प्रयत्नः। अत्र वयं कृष्णयजुर्वेदीय तैत्तिरीयसंहितानुसारं रुद्राध्यायं यदा कुर्मः, तत्र एतेषां मुखानाम् उल्लेखः अस्ति। सद्यो जातं प्रपद्येऽहं सद्यो जाताय वै नमो नमः, भवे भवे नाति भवे भवस्वमाम्। पुनः वामदेवाय नमो, ज्येष्ठाय नमः, श्रेष्ठाय नमः, कालाय नमः, कलविकरणाय नमो, बलविकरणाय, अघोरे एभ्यो धघोरे एभ्यो घोरघोरतरेभ्यः। एकैकस्य नाम्नः एकैकमन्त्रः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः इत्युक्ते ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् इति वेदः बोधयति। अतः वेदे शिवतत्त्वम् अस्ति। महता प्रमाणेन शिवतत्त्वस्य वर्णनं कृतं। ये केचन शिवतत्त्वस्य स्वरूपम् अज्ञात्वा द्वेषं कुर्वन्ति, ते वेद अनभिज्ञाः इत्येव। बहुत्र कुर्वन्ति बहवः, शिवतत्त्वं न जानन्ति। शिवः इति पौराणिकशिवः एकः, वैदिकशिवः एकः। पुराणेषु इन्द्रमपि परिवर्तितवन्तः, विष्णुं परिवर्तितवन्तः, शिवं परिवर्तितवन्तः। अतः पुराणकथासु यद्रूपमस्ति तदेव वेदेषु वस्तुतः तदेव भाव्यं। परन्तु किं भवति, तत्र इन्द्रः परमेश्वरः, पुराणेषु इन्द्रः देवतानाम् अधिपतिः, परन्तु नारायणापेक्षयापि अवरः। एवं भेदाः सन्ति। अतः शिवः कः इत्युक्ते, वयं स्वयं किमपि पठित्वा द्वेषं कर्तुं शक्नुमः, परन्तु ये शिवतत्त्वं स्वीकुर्वन्ति तान् पृच्छामश्चेत् ते सम्यक् बोधयन्ति। शिव इति काश्मीरशैवदर्शने नाकुलीशपाशुपत इति गुजरात् प्रान्ते, वीरशैव इति कर्णाटकप्रान्ते,
एवं शिवतत्त्वम् अस्ति, तद् अस्माभिः बोद्धव्यं। किं ते बोधयितुम् इच्छन्ति? ते व्यक्तिविशेषं कमपि मनुष्यं शिवमिति वदन्ति, अथवा किमपि परमतत्त्वं शिवशब्देन बोधयितुम् इच्छन्ति इति अस्माभिः द्रष्टव्यम्। एवं पञ्च परमशिवस्य मुखानि: सद्योजात, वामदेव, अघोर, तत्पुरुष, ईशान। एकैकस्मात् तन्त्रं विकसितम्, अर्थात् बहिर्निर्गतं। तादृश तन्त्राणि यथा कामिक, योगज, चिन्त्य, करण, अजित इति सद्योजातात्, दीप्त, सूक्ष्म, सहस्र, अंशुमत्, सुप्रभेद इति वामदेवतः, विजय, निश्वास, स्वायंभुव, आग्नेय, वीर इति अघोरात्। तर्हि एतेन किं बोध्यते? अस्माकं भारतदेशे विभिन्न प्रदेशेषु विकसितानां तन्त्राणाम् आविर्भावः परमशिवस्य एतेभ्यः पञ्चभ्यः मुखेभ्यः, पञ्चमुखेभ्यः एव तन्त्रं विनिर्गतम् इति ते पश्यन्ति। परन्तु एकैकस्यापि प्रकारस्य एकैकः ऋषिः भवति। कौशिक ऋषिः, काश्यप ऋषिः, तथा भरद्वाज ऋषिः, गौतम ऋषिः, अगस्त्य ऋषिः इति। तस्य तद्रूपमपि ब्रह्मा, विष्णु, रुद्र, महेश्वर, सदाशिव रूपमपि भवति। एकैकमुखम्, एकैक ऋषिः, एकं प्रधानतन्त्रं, पुनः प्रधानशक्तिरपि भवति। सद्योजातमुखात् सृष्टिशक्तिः, वामदेवमुखात् स्थितिशक्तिः, अघोरात् संहारशक्तिः, तत्पुरुषमुखात् तिरोधानशक्तिः, ईशानमुखात् अनुग्रहशक्तिः इति। एवं तन्त्रप्रकारेभ्यः काश्मीरशैवदर्शनं विकसितं। तन्त्राणि ईश्वरस्य पञ्चमुखेभ्यः विनिर्गतानि इति तेषां विश्वासः। तत्र 64 भैरवतन्त्राणि भवन्ति। भैरवतन्त्राणि इति अद्वैतपराणि, तान्यपि इतोपि विकसितानि। एवं क्रमः, इयं परम्परा इति। अत्र आगमग्रन्थाः भवन्ति काश्मीरशैवदर्शने। आगमग्रन्थाः आगम निगम इति उभयत्र लघुभेदः। आगतात् शिववक्त्रात् इति वदन्ति, अर्थात् शिवः वदति, पार्वती शृणोति, तर्हि आगमः। यदि पार्वती वदति, शिवः शृणोति, तत्र निगमः इति। आगम निगम। वयं निगमागम इति वदामः, निगमागमतत्त्वज्ञम् इति वदामः। अन्नमाचार्यकीर्तनासु अपि भवति। परन्तु किमस्ति एतत् इत्युक्ते, काश्मीरशैवदर्शने तन्त्रशास्त्रप्रकार अनुसारं यत्र शिवः वक्ता, पार्वती श्रोत्री, तत्र आगमः। यत्र पार्वती वक्त्री, शिवः श्रोता, तत्र निगमः इति द्वयोरपि भेदः। तत्र शैवागमाः 28 शैव आगमाः भवन्ति, यथा यामल, रुद्रयामल इत्यादि। वैष्णव आगमाः पाञ्चरात्र संहिता इत्यादि मिलित्वा 8,100 108 वैष्णवागमाः। पुनः शाक्त आगमाः सन्ति। शाक्त आगमाः अर्थात् शक्ति संप्रदाये अनुसृयमाणाः, अवलम्ब्यमानाः आगमाः। इतोपि उपागमाः सन्ति। परन्तु पश्यन्तु, सर्वत्र आगमग्रन्थेषु 4 खण्डानि भवन्ति, अर्थात् भागाः। योगखण्डं, क्रियाखण्डं, चर्याखण्डं, विद्याखण्डम् इति। तत्र सः विषयः सुष्ठु बोध्यते। एवं रीत्या आगमग्रन्थं वयं हस्ते स्वीकुर्मः, तर्हि तत्र 4 चैप्टर्स्। एकस्मिन् अध्याये योगविषयकविचारः, एकस्मिन् अध्याये क्रियाः नाम योगक्रियाः, दीक्षा इत्यादि क्रियाः भवन्ति। तदनन्तरं चर्या, किम् आचरणीयम् इति।
अनन्तरं किं ज्ञातव्यं तद् विद्या एवम् अस्माकम् आगमग्रन्थेषु भवति। इदानीं किञ्चित् वयं दर्शनं प्रविशामः। प्रसिद्धाः आचार्याः तेषां सिद्धान्ताः के इत्युक्ते तत्र श्रीकण्ठः इति नीलकण्ठाचार्यः आसीदेव। पूर्वं काश्मीरेषु त्रयम्बकः इति एकः आचार्यः, सः अद्वैतम् अनुसृतवान्। आमर्दकः इति अपरः आचार्यः, सः द्वैतं स्वीकृतवान्। श्रीनाथः इति केवलम् अद्वैतम्। एवं रीत्या ते प्रधानाः आचार्याः तत्र, तेषां द्वारा इदं दर्शनं विकसितम् इति। परन्तु एतत्तु मूलम्, इतः पुनः अग्रे विकसितं। तत्र वयं क्रम कुल स्पन्द प्रत्यभिज्ञा इति चतुष्टयं पश्यामः। अर्थात् काश्मीरशैवदर्शनम् इत्युक्ते इदानीं चतुष्टयं: प्रत्यभिज्ञा, क्रमः, कुलं, स्पन्दः इति। प्रत्यभिज्ञा, क्रम, कुल, स्पन्द, एतानि चतुष्टयानि किं भवति? काश्मीरशैवदर्शनं भवति। एकैकस्य एकैकः प्रवर्तकः। प्रत्यभिज्ञा इति इटली तादृशप्रदेशेषु अपि रिसर्च् अभवत्। प्रत्यभिज्ञा दर्शनं सोमानन्द इति आचार्यात् विकसितम्। क्रम इति दर्शनम् एरकनाथ, अस्माकं नवनाथेषु नास्ति नाम। नवनाथेषु मत्स्येन्द्रनाथ, गोरखनाथ, गहनीनाथ, चर्पटनाथ, चौरंगीनाथ इति वयं जानीमः। एरकनाथ नास्ति, परन्तु तत्र परम्परायां स्यात्। परन्तु सः यद् दर्शनम् उक्तवान् क्रमदर्शनं। पुनः इदानीं वयं जानीमः शीला दीक्षित, शीला कौल् इति नामानि। कौल् इति काश्मीरेषु कुल सम्प्रदायस्य सः जनः, कुल सम्प्रदायस्य, अतः कौल इति आगच्छति। कौल सम्प्रदायस्य सुमतीनाथः इति एकः आचार्यः। स्पन्दशास्त्रमस्ति, द इनिशियल् इम्पेटस्, इनिशियल् वैब्रेशन्, तद्दृष्ट्या स्पन्दशास्त्रं ते विकसितवन्तः। आधुनिकविज्ञानेपि सम्पूर्णस्य विश्वस्य आविर्भावस्य प्रथम क्षणे स्पन्दः यः आसीत्, सः स्पन्द एव सम्पूर्णजगतः मूलस्पन्दः इति। यथा द इनिशियल् मूमेण्ट् इति, तस्य वसुगुप्तः इति आचार्यः। एवं सोमानन्दः, एरकनाथः, सुमतीनाथः, वसुगुप्तः इति आचार्याः तत्तद्दर्शनं ते विकसितवन्तः। इदानीं पश्यन्तु, आगमशास्त्रं, स्पन्दशास्त्रं, प्रत्यभिज्ञाशास्त्रम् इतोपि वयं कण्डेन्स् कुर्मः। यतः काश्मीरेषु त्रिकदर्शनम् इति एकं नाम अस्ति। त्रिकं नाम ग्रूप् आफ् त्री, त्रिकम् इति। ग्रूप् आफ् त्री इत्युक्ते पर, अपर, परापर, परतत्वम्, अपरतत्वं, परापरतत्वम्। अस्माकं सम्पूर्णं यूनिवर्स् आगच्छति तन्मध्ये। परमिति ट्रान्सेण्डेण्टल् रियालिटी, अपरम् इति इमनेण्ट् रियालिटी, परापरम् इति that which is sometimes transcendent, sometimes immanent इति उभयविधं। तादृशम् एकं ते दर्शितवन्तः। अतः पर, अपर, परापर इति त्रयं वदति तर्हि त्रिकम्। तथा क्रम, कुल, प्रत्यभिज्ञा एतत् त्रयं वदति चेत् त्रिकम्। अथवा चैतन्यम् अर्थात् जीवः, ईश्वरः, प्रकृतिः इति त्रयं वदति चेदपि त्रिकम्। तर्हि त्रिक इति शब्दस्य भिन्नार्थाः व्याख्यानेषु दृश्यन्ते। तदनुसारं त्रयम् आवश्यकम्। अत्र यदि वयं कुल, क्रम इति पृथक् स्थापयामः,
तर्हि प्रधानतया प्रत्यभिज्ञा, स्पन्दशास्त्रम्, अनन्तरम् आगमशास्त्रम् इत्येव प्रधानतया दृश्यते। अतः भवन्तः काश्मीरशैवदर्शनं यदि ज्ञातुम् इच्छन्ति तर्हि आन्लैन् इंटरनेट् आर्कैव्स् मध्येपि लभ्यन्ते ग्रन्थाः। शिवसूत्राणि, स्पन्दकारिकाः, प्रत्यभिज्ञा हृदयं क्षेमेन्द्रस्य, विज्ञानभैरवतन्त्रं, तन्त्रालोकः, तन्त्रसारः, एतानि ग्रन्थान् किञ्चित् समयं दत्वा पठन्ति चेत् प्रत्यभिज्ञा दर्शनं, स्पन्ददर्शनं, कुलदर्शनं, क्रमदर्शनम् इति एतानि दर्शनानि भवन्तः बोद्धुं शक्नुयुः। इदानीं किञ्चित् वयं विषयं प्रविशामः। पश्यन्तु, अत्र सम्पूर्णस्य विश्वस्य कति तत्त्वानि, यतः तत्त्वज्ञानम् आवश्यकं, तर्हि कति तत्त्वानि पश्यन्तु। अद्वैतं किं वदति? ब्रह्म परमम्। द्वैतं किं वदति? सांख्यं वा योगः वा? द्वयं प्रकृतिः पुरुषः इति परमम्। परन्तु केचन सन्ति, ते इतोपि वर्धयित्वा प्रकृतिः, जीवः, ईश्वरः इति त्रयं स्वीकुर्वन्ति। तर्हि एकं वदन्तः सन्ति, द्वयं वदन्तः सन्ति, त्रयं वदन्तः सन्ति। एवं क्रमशः सप्ततत्त्वानि, सप्तपदार्थान् वदन्ति वैशेषिकाः, 16 पदार्थान् वदन्ति नैयायिकाः, 24 अथवा 25 तत्त्वानि कथयति सांख्ययोगशास्त्रम्। तर्हि काश्मीरदर्शने कति तत्त्वानि इति पृष्टे तस्य उत्तरं काश्मीरदर्शने 36 तत्त्वानि। सो our analysis of the universe किं करोति? It classifies into 36 categories. अर्थात संपूर्णं विश्वं 36 लेयर्स मध्ये भवति। वयं यत्र स्मः ततः अस्माभिः उपरि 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 तत् तत्त्वं ज्ञातव्यम्। वयं यत्र स्मः तदेव परमं न, ततः सूक्ष्मं, सूक्ष्मतरं, सूक्ष्मतमं तथा अस्माभिः गन्तव्यम् इति शास्त्रं बोधयति। अतः वयम् इदानीं 36 पश्यामः। प्रथमं भवन्तः अधः पश्यन्तु, इम्प्योर् इति अस्ति। 12 to 13, 6, 12, 13, 14, 15, 16 इति 36 पर्यन्तं यानि तत्त्वानि सन्ति, एतानि अशुद्धतत्त्वानि। शुद्ध इत्यस्य अर्थः चैतन्यांशः अधिकः। शुद्धम् अर्थात् तत्र चैतन्यांशः अधिकः। अशुद्धतत्त्वं नाम चैतन्यांशः अत्यन्तं न्यूनः। अतः एतत् सर्वं जडम्। अत्र किं किम् आगच्छति? पञ्चभूतानि अर्थात् अस्माकं पृथिवी, आपः, तेजः, वायुः, आकाशः। तेषां पञ्चभूतानां मूलं पञ्चतन्मात्राणि, रूप, रस, गन्ध, स्पर्श, शब्दः इति। पुनः अग्रे कर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि। एतत् सर्वमपि अशुद्धमेव। तदुपरि सूक्ष्मं मनः, तस्मादपि सूक्ष्मम् अहङ्कारः, ततोपि सूक्ष्मं महत्तत्त्वं, ततोपि सूक्ष्मं प्रकृतिः इति प्रधानतत्त्वं, ततोपि सूक्ष्मं पुरुषः इति। पश्यन्तु, सांख्यदर्शनम् अत्र तिष्ठति, अत्रैव समाप्तं। ते वदन्ति पुरुषः प्रकृतिः इति अन्तिमं, ततोपि किमपि नास्ति। प्रकृतेः सुकुमारतरा नास्तीति मे मतिः इति सांख्यकारिकासु अन्ते आगच्छति। तर्हि प्रकृत्यपेक्षया सूक्ष्मतरं तत्त्वं नास्ति इति ते वदन्ति। वस्तुतः किं वक्तव्यं? वयं न जानीमः इति वक्तव्यं, परन्तु नास्ति इति वदन्ति। अपरे
तादृशं सूक्ष्मतमं तत्त्वम् अस्ति इति दर्शयितुं ग्रन्थान् रचयन्ति। अत्र काश्मीरशैवदर्शने केवलं एतावन्ति तत्त्वानि अशुद्धतत्त्वानि, परन्तु इतोपि वयं सूक्ष्मदशां गच्छामः तदा शुद्ध अशुद्ध सम्मिश्रतत्त्वं, शुद्धाशुद्ध सम्मिश्रतत्त्वं भवति। अर्थात् तत्र किञ्चित् शुद्धं किञ्चित् अशुद्धं। तत् कथम् इत्युक्ते पश्यन्तु, तत्र षष्ठं तत्त्वं माया, सप्तमं तत्त्वं कला, अष्टमं तत्त्वं विद्या, नवमं रागः, दशमं तत्त्वं कालः, एकादशतमं तत्त्वं नियतिः इति। शिवदृष्टौ सोमानन्दः इति आचार्यः विवरणं ददाति। मायातः कला, कलातः विद्या, विद्यातः रागः, रागः एतस्मात् कालः, कालात् नियतिः इति उत्पत्तिक्रमः। तर्हि वयं पश्यामः, प्रकृतिपुरुषतत्त्वम् अस्ति खलु, प्रकृतितत्त्वं पुरुषतत्त्वं। साङ्ख्यदर्शने एतदेव अन्तिमं, परन्तु काश्मीरशैवदर्शने दर्शयन्ति प्रकृतिपुरुषतत्त्वाभ्यां परस्तात् सूक्ष्मं नियतिः। अतएव मम्मटाचार्यः काव्यप्रकाशस्य आरम्भश्लोके नियतिकृतनियमरहितां ह्लादैकमयीम् अनन्यपरतन्त्राम् इति वदति। तर्हि नियतिः इति विधिः, तदुपरि कालः, कालस्य कारणं रागः, तत्कारणं विद्या, तत्कारणं कला, तत्कारणं माया। माया इति महामाया, माया इति द्वयं। तत्र माया इति अष्टमं तत्त्वं भवति, क्रमे वयम् अग्रे द्रक्ष्यामः। परन्तु माया इति अद्वैतेपि अस्ति, शङ्कराचार्याणाम् अद्वैते, परन्तु माया शङ्कराचार्याणाम् अद्वैते उपाधिः, अर्थात् ईश्वरेण अथवा निर्गुणब्रह्मणा सह भवति इति माया। वल्लभाचार्य शुद्धाद्वैते माया ब्रह्मणः शक्तिः न तु उपाधिः इति, अयं भेदः। परन्तु माया इति तत्र तिष्ठन्ति। एते वदन्ति काश्मीरशैवदर्शने वस्तुतः मायायाः परस्तात् शुद्धम् एकं तत्त्वम् अस्ति, शुद्धं तत्त्वं। तत्र किं किं भवति? तत्र सद्विद्या, ईश्वरः, सदाशिवः, शक्तिः, शिवः इति एकापेक्षया एकं पूर्वपूर्वं शुद्धं, शुद्धतरं, शुद्धतमं। तर्हि पूर्णरीत्या ज्ञानमात्रमेव कुत्र भवति? शक्तिमात्रं कुत्र भवति? शिवे। अतः शिवः इति नाम काश्मीरशैवदर्शने वा भवतु, वीरशैवदर्शने वा भवतु, परतत्त्वस्य नाम। यथा वैष्णवदर्शनेषु विष्णुः, नारायणः इति परः, तथा शैवदर्शनेषु शिवः परः। सः शिवः सर्वदा शक्त्या सह भवति। अतएव शिवशक्त्योः अविनाभावसम्बन्धः। अयं विषयः महाराष्ट्रेषु साङ्गदेवपासष्टी इति एकस्मिन् ग्रन्थे ज्ञानेश्वर महाराजः बहु सम्यक् दर्शितवान्, यत् मूलिकदेव देवदेवी इति नाम दत्तवान्। देवदेवी इति अर्थात् शिवः शक्तिः इति। अपरे आचार्याः तत्र विवरणं कुर्वन्ति, शिवः शक्तिः इत्युक्ते ज्ञानं तद्वृत्तिः इत्यपि विवरणम् अस्ति। एवं शिवतत्त्वं शक्तितत्त्वं। ततः सदाशिवः, ईश्वरः, सद्विद्या, ततः माया इत्यादि क्रमेण अधः। इदानीं पश्यन्तु, हाइएस्ट रियालिटी कथं भवति। अत्र बीइंग एंड बिकमिंग, इमान्युएल कांट फिलॉसफी इव एक्सिस्टेंशियलिज्म इव बहु सूक्ष्म चिन्तनम्। अधः वयं यत्र स्मः
अहम् इदम् इति द्वयं दृक् दृश्य समानता अस्ति मी and the object of knowledge इति द्वयं subject object balance अस्ति equilibrium परन्तु किञ्चित् उपरि पश्यामः अहम् इति dominant भवति इदमिति predominant न भवति अतः next इदम् आगच्छति अहमिति प्रथमम् अहमिति विमर्शः इदमिति प्रकाशः विमर्श प्रकाश इति द्वयं शिवतत्त्वे भवति अतः शिवः किं करोति इत्युक्ते प्रकाश विमर्शमयः शिवः इति तेषां विवरणं प्रकाशः इति यथा सूर्यः प्रकाशयति अग्निः प्रकाशयति तथा शिवतत्त्वं प्रकाशयति परन्तु शिवतत्त्वम् अन्येषामिव यथा अन्य तत्त्वानि जडानि सन्ति तथा शिवतत्त्वं जडं नास्ति तद् दर्शयितुम् अत्र विमर्शः इति एकः शब्दः यदि विमर्शः न भवति तर्हि डेड् मैटर् भवति यदि विमर्शः आगच्छति सेल्फ कॉन्शियसनेस आगच्छति तथा उभयं मैटर् एंड कॉन्शियसनेस तत्र कॉन्शियसनेस डोमिनेंट भवति चेत् द्वितीय स्तरः ततोपि सूक्ष्मः प्योर शिवतत्त्व शुद्धं शिवतत्त्वं यत्र इदं नास्त्येव अहं मात्रम् अहं तदनन्तरम् अहंतः किञ्चित् इदं तदनन्तरम् अहम् इदं समानं जीवदशायाम् अहम् इदं समानं भवति अयम् अध्यासः इति शङ्करभगवत्पादानां वचनं सूत्रभाष्ये ते कथयन्ति अध्यासो नाम अतस्मिन् तद्बुद्धिरित्यवोचाम अतस्मिन् तद्बुद्धि अर्थात युष्मदस्मत् प्रत्यय गोचरयोः विषय विषयिणोः तमः प्रकाशवद् विरुद्ध स्वभावयोः इति यथोक्तं तथा विषय विषयी अर्थात दृक् दृश्य रूपेण अहम् इदम् एतत् सर्वं मिश्रितं भवति चेत् जीवः इति एते दर्शयन्ति पुनः पश्यन्तु क्रमेण आगच्छामः एकं शिवतत्त्वं तत् शिवतत्त्वं विश्वोत्तीर्णं विश्वमयम् एतद् वैष्णवदर्शनेषु न स्वीकुर्वन्ति प्रायः विश्वमयं वदन्ति परन्तु शिवस्य विश्वोत्तीर्णरूपमस्ति अर्थात् विश्वं सर्वं मैनिफेस्टेड परन्तु यत् तत्र न भवति तत्र शिवः अस्ति अतः शिवः विश्वमयः विश्व उत्तीर्णः इति शिव इति तत्त्वात् क्रिया यत्र आरभ्यते तत्र शक्तितत्त्वम् आगच्छति शिवः इति ज्ञानं शक्तिः इति क्रिया उभयम् आगच्छति सः द्वितीय क्रमः तृतीयक्रमे सदाशिवः चतुर्थे ईश्वरः पुनः सद्विद्या माया पुरुषः प्रकृतिः इति क्रमः एवं वयं प्रकृतिमध्ये स्मः इदानीं पुरुषस्य ज्ञानं भवतु तदनन्तरं मायाज्ञानं तदनन्तरं सद्विद्यामाया ज्ञानं ततः ईश्वरज्ञानं ततः सदाशिवज्ञानं ततः शिवशक्तिज्ञानं तदा सः योग्यो भवति प्योर परमशिवतत्त्वं ज्ञातुम् इति एवं तत्त्वानि तर्हि इदानीं कः शिवः कः सदाशिवः कः ईश्वरः इत्युक्ते यत्र केवलम् अहं मात्रमस्ति शिवः अहम् इदम् इति प्रथमम् अहं तदनन्तरम् इदम् आगच्छति तर्हि सदाशिवतत्त्वं तत्र अनुग्रहशक्तिः प्रधाना सदाशिव तत्त्वे अनुग्रहशक्तिः प्रधाना ईश्वरतत्त्वे इदम् अहं पश्यन्तु आपोजिट् अभवत् व्यतिक्रमः अहमिदं सदाशिवः इदमहम् ईश्वरः तत्र शनैः शनैः इदमिति डोमिनेंट भवति अर्थात् मैनिफेस्टेशन टुवर्ड्स सॉलिड मैटर इव टुवर्ड्स व्यक्त
manifested प्रपञ्चः तत्र तिरोधानम् इति शक्तिः अर्थात् इदानीं शिवः शनैः शनैः तिरो भवति शनैः शनैः शिवः सदाशिवः इति तिरो भवति चेत् इदानीं द्वैतम् आगच्छति तदा ईश्वरः तिरोधानम् अत्र प्रधानं तिरोधानं नाम कन्सील्मेंट हाइडिंग समथिंग सा दशा एवं शिवस्य स्वरूप विषये प्रधान बिन्दवः शिवस्य साक्षात् दर्शनं कर्तव्यं तत्र वस्तुतः कोऽपि उपायो नास्ति अस्माकम् उपायः अधः विश्वमयः विश्व उत्तीर्णः इति तस्य स्वरूपं सः स्वतन्त्रः स्वतन्त्रः इत्युक्ते क्रियां कर्तुं शक्तः इति एतदेव अन्तरम् अर्थात् शङ्कराचार्याणाम् अद्वैतस्य काश्मीर अद्वैतस्य मध्ये भेदः कः इत्युक्ते शङ्कराचार्याः ब्रह्मणि क्रियां न वदन्ति ब्रह्म निष्क्रियम् इति वदन्ति परन्तु काश्मीर शैवदर्शने ब्रह्म निष्क्रियं नास्ति ब्रह्म सक्रियमेव अयं भेदः प्रमुखभेदः प्रकाश विमर्श रूपं शक्ति अभिन्न रूपम् एतत् सर्वं मिलित्वा शिवः इति तस्य स्वरूपम् इदानीं शिवशक्ति सम्बन्धः कः इत्युक्ते शिवः इति तेन सर्वदा एकरूपा शक्तिः अभिन्ना शक्तिः इति तर्हि शिवात् शक्तिं वा शक्तेः शिवं वा वयं पृथक् कर्तुं न शक्नुमः एतत् कथमस्ति इत्युक्ते यद् एते वदन्ति मम मनसि आगच्छति 20th सेञ्चुरी बिगिनिङ्ग् मध्ये ऐन्स्टैन् महोदयः रिलेटिविटी इति उक्तवान् स्यात् तादृशं समानं E is equal to mc square इव एनर्जी and matter केवलं रूपभेदः एतेपि वदन्ति यदा शिवः प्रकटितो भवति तर्हि शक्तिः यदा शक्तिः तिरोहिता भवति शिवः so the shakti when it is withdrawn what remains is shiva when shiva manifests himself it is shakti so this is actually the difference between shiva and shakti etat ekam te vadanti एताः शक्तयः वस्तुतः एका शक्तिर्नास्ति अनन्तशक्तयः अग्रे पश्यामः अनन्तशक्तयः तद्वारा सः कार्यं करोति इति घोर अघोर रूपाः इमाः शक्तयः काश्चन घोररूपाः काश्चन अघोररूपाः इति शक्तिविषये इदमेकं तत्त्वमस्ति तेषां काश्मीर शैवदर्शने अन्ततो गत्वा पदार्थत्रयम् आगच्छति सुप्रीम परमतत्त्वं शिवः तस्य सृष्टिकारणं शक्तिः अर्थात् सः शक्तिद्वारा सृष्टिं करोति तत्र यदा शिवः मर्यादां प्राप्नोति when Shiva is restricted in time and space it is Jiva so Jiva is none other than Shiva but restricted in time and space iti limitations agachanti etat limitation esha maryada tiraskaraniya asmabhihi dura utsaraniya iti tadartham त्रयः उपायाः कथिताः आणवोपायः शाक्तोपायः शाम्भवोपायः इति वयं द्रक्ष्यामः एवं त्रयमस्ति तत्र पराशक्तिः अपराशक्तिः परापरशक्तिः इति पराशक्तिः इत्युक्ते ट्रान्सेंडेंटल एनर्जी पराशक्तिः अपराशक्तिः इत्युक्ते या अत्र भूलोके अन्यत्र दृश्यते सा परापरशक्तिः
वस्तुतः एषा शक्तिः कनेक्टेड टू वन, कनेक्टेड टू द अदर इति उभयत्रापि कनेक्शन भवति तस्याः परापर शक्तिः इति। इतोपि शक्तयः सन्ति खलु, चित् शक्तिः, ज्ञानशक्तिः, आनन्दशक्तिः, इच्छाशक्तिः, क्रियाशक्तिः, विद्याशक्तिः, महामाया, माया इति एताः सर्वाः अपि शक्तयः एव। तत्र अष्टमस्थाने आगच्छति माया। माया कारणात् कञ्चुकं नाम आवरणं भवति इति काश्मीरशैवदर्शनं। यत्र कवर् भवति, अज्ञानम् आगच्छति, तत्र शिवः जीवो भवति। अतः जीवः शिव एव इति एतेपि वदन्ति। एतद् वयं किञ्चित् चार्ट् रूपेण पश्यामः। शिवतत्त्वं, प्रकाश विमर्श, कॉन्शियसनेस एंड लाइट। शक्तितत्त्वं, ओनली लाइट। सदाशिवतत्त्वं, अहम्। ईश्वरतत्त्वं, इदं। शुद्धविद्यातत्त्वं, अहम् इदं समानता। एवं अर्थात फ्रॉम सटल टू द ग्रॉस एवं तेषाम् उद्गमः। पुनः इदानीं शुद्ध अशुद्ध तत्त्वं, यथा काल, नियति, राग, विद्या, कला। कलातत्त्वात् क्रमेण एताः कलाः भवन्ति। अत्र एतत् शुद्धम् अशुद्धम् उभयमपि। कालतत्त्वमिति टाइम, नियतिः इति स्पेस, राग इति डिजायर, विद्यातत्त्वमिति नॉलेज, कलातत्त्वम् इति पावर। एवं तत्त्वानि। एतत् सर्वं माया मध्ये आगच्छति इति काश्मीर शैवदर्शने माया मध्ये एव आगच्छति। पुनः एतत् सर्वं सांख्यानां दर्शने आगच्छति। एतत् तेषां सृष्टिक्रमः इति। अत्र पुरुषः इति जीवः, प्रकृतिः इति शक्तिः, उभयं मिलित्वा बुद्धितत्त्वं सृजति। बुद्धितत्त्वे तस्मिन् समये सत्वं न भवति, परन्तु यदा रजोगुणः भवति तदा पञ्चतन्मात्राणां तत्र इन्द्रियाणां सृष्टिर्भवति। तमोगुणाधिक्ये तन्मात्राणां भूतानां सृष्टिर्भवति। एवं सांख्यदर्शनेपि सृष्टिः दर्शिता, परन्तु ततः अपि सूक्ष्म तत्त्वं किमपि अस्ति इति ते नोक्तवन्तः, नाङ्गीकृतवन्तः। पुनः इदानीं वयं पश्यामः, एतादृशं शिवतत्त्वं प्राप्तुम् अस्माभिः किं कर्तुं शक्यते? अस्माभिः जीवने कश्चन एकः उपायः आश्रयितुं शक्यते। कः? अणु उपायः, शाक्त उपायः, शाम्भव उपायः इति उपायत्रयं काश्मीरशैवदर्शने आत्मसाक्षात्कारस्य कृते। के ते उपायाः? एकैकः उपायः किञ्चित् विलक्षणः। पश्यन्तु, उत्तम अधिकारिणां कृते, टॉप एक्सलेंट, तेषां कृते शाम्भवोपायः। मध्यमानां एवरेज तेषां कृते शाक्त उपायः। डल फेलोस् तेषां कृते आणवोपायः। आणव उपाये किं किम् आगच्छति? आसनं, प्राणायामः, सेवा, पूजा, अर्चना, तीर्थयात्रा, उपवासः इति शरीरं मनः इति द्वयम् उपयुज्य यत् क्रियते तत् सर्वम् अधम उपायः। मध्यम उपाये, शाक्तोपाये स्वाध्यायः, ध्यानं, प्रज्ञा, मेडिटेशन, अनन्तरं मनोरूपेण मन्त्राणाम् उच्चारणम्, एतत् सर्वम्। इतोपि उत्कृष्टस्थले शाम्भवोपायः, तत्र एतत् सर्वम् आगच्छति। तत्र ज्ञानं प्रधानम्। अत्र ज्ञानोपायः इति, ज्ञानं प्रधानम्। अस्माकं मध्ये चैतन्यं कथमस्ति, कथं कार्यं करोति, कथं विलसति इति अस्माकं ज्ञानं तत्र भवति। तर्हि शाम्भवोपायः, अत्रापि दीक्षा प्रधाना। एवमुक्त्वा इदानीं शाम्भवोपायः उत्तमाधिकारिणां कृते,
आणवोपायः अधमानां कृते, शाक्तोपायः मध्यमानां कृते। अर्थात् सर्वोऽपि जनः स्वस्वयोग्यतानुसारं तं तम् उपायम् आश्रयति, अयं निर्णयः। तर्हि अहं किं करोमि? अहं मम योग्यतां दृष्ट्वा तत् स्वीकरोमि, अपरः तस्य योग्यतां दृष्ट्वा तत् स्वीकरोति, एवम्। अतः योग्यता आवश्यकी अधिकारस्य कृते इति। एवं वयं यदा काश्मीरशैवदर्शनं पश्यामः तर्हि शङ्कराचार्याणाम् अद्वैतदर्शनात्, रामानुजाचार्याणां विशिष्टाद्वैतदर्शनात्, मध्वाचार्याणां द्वैतदर्शनात्, इतोपि निम्बार्क इत्यादि आचार्याणां दर्शनेभ्यः विलक्षणं दर्शनमिदं, यत्र अस्माकं विश्वं, जीवः, ईश्वरः एतत् सर्वमपि बहु सूक्ष्मरीत्या विवेचितं, निरीक्षितं, तथा सिद्धान्ताः कृताः इति अस्माकं तन्त्रालोकः, तन्त्रसारः, प्रत्यभिज्ञाहृदयम् इत्यादि ग्रन्थद्वारा अस्माभिः बोद्धुं शक्यते इति एतावत् अद्यतनम्। इदानीं भवन्तः प्रष्टुं शक्नुवन्ति, यदि अधिकं जानन्ति वक्तुं शक्नुवन्ति, चर्चां कर्तुं शक्नुवन्ति। आधुनिके काले अत्र प्रमाणं, परमप्रमाणम्, अथारिटी इत्युक्ते पूर्वं लक्ष्मण जू महोदयाः आसन्, तदनन्तरं नवजीवन रस्तोगी महोदयाः, एवं काश्मीरशैवदर्शने परमप्रामाणिकाः आचार्याः अद्य यावत् आगताः, परन्तु इदमपि एकमस्ति इति द्रष्टव्यम्। मनोज महोदय पृच्छतु। नमस्कारः आचार्य। नमो नमः। अयं कश्चन प्रश्नः। षड्दर्शनेषु न्यायवैशेषिक योगसाङ्ख्य मीमांसा अद्वैत इति वेदान्तदर्शनेषु तत् कथं काश्मीरशैवदर्शनस्य उल्लेखः सामान्यतया न क्रियते इति? सत्यं। तत्र प्राचीनकाले वस्तुतः षड्दर्शनानि अपि नासन्, केवलं दर्शनत्रयमासीत्। कौटिल्य अर्थशास्त्रे त्रीणि दर्शनानि ते उक्तवन्तः। साङ्ख्यशब्देन योगः, न्यायशब्देन वैशेषिकम् आगच्छति इति, मीमांसा इति एकमेव शास्त्रमिति। परन्तु तदनन्तरकाले षड्दर्शनानि आगतानि, तदनन्तरकाले षोडशदर्शनानि आगतानि। सर्वदर्शनसङ्ग्रहे काश्मीरशैवदर्शनम् इति उभयतः स्वीकृतं। शैवदर्शनं प्रत्यभिज्ञादर्शनम् इति पृथक् पृथक्। अतः कालक्रमेण एतानि दर्शनानि आगतानि तस्मिन् काले, अतः तेषामपि दर्शनेषु अन्तर्भावः करणीयः इति दृष्ट्या एतत् कृतम्। अन्यथा तु वेदान्तः इति वक्तुं न शक्यते काश्मीरशैवदर्शनं, यतः वेदान्तः इति उपनिषदाधारेण, ब्रह्मसूत्राधारेण, भगवद्गीताधारेण तत्त्वं प्रतिपादयति चेत् एते किं कुर्वन्ति? एते आगमाधारेण, तन्त्राधारेण प्रतिपादयन्ति, अतः वैदिकमपि वक्तुं न शक्यते, सा समस्या। अस्तु। अपरः लघुप्रश्नः। अत्र काश्मीरशैवदर्शनम् अद्यत्वे यः देशः काश्मीराख्यः, तत्रैव इदं दर्शनं विकसितम् अभवत् वा अन्यत्र कुत्रचित् वा इति? न, तत्रैव महान्तः आचार्याः आविर्भूताः, तयेव विकसितवन्तः। किञ्चित् अग्रेपि तत्र गतमिदं दर्शनं, तस्य एकं प्रतिबिम्बनं महाराष्ट्रेष्वपि दृश्यते। कालिदासः स्वकाव्येषु अपि तत्र काश्मीरशैवदर्शन बीजानि दर्शितवान्। अतः अस्ति मध्यप्रदेश, महाराष्ट्र, उत्तरप्रदेश, तत्र नाथसम्प्रदायः किञ्चित् भिन्नः एतस्मात् एवं। धन्यवादः आचार्य। स्वागतम्। इतोपि जिज्ञासा? यदि प्रश्नाः सन्ति तत्र बाक्स् मध्ये। नमस्ते महोदय। नमो नमः। 36 तत्त्वेषु कला इत्युक्ते किं महोदय? माया
हाँ, कला इति लिमिटेशन्, माया कारणेन कला इति एक लिमिटेशन् आगच्छति। कला प्रकाराः सन्ति तत्र। ते किं वदन्ति, यदा जीवः द्वैतम् अधिकं स्वीकरोति तर्हि सकलः, अर्थात् तत्र आणवमलं, मायीयमलं, कार्मिकमलम् इति मलत्रयमस्ति इति। परन्तु सः शनैः शनैः आणवमलं त्यक्त्वा अग्रे गच्छति, केवलं मलद्वयं भवति, तर्हि सः इतोपि किञ्चित् सकलः, ततः विज्ञानाकलः इति, ततोपि किञ्चित् सूक्ष्मं गच्छति, तदा सः अकलः इति भवति। तर्हि एवं कला इत्युक्ते लिमिटेशन् इत्येव। धन्योऽस्मि महोदय। स्वागतं। नमो नमः महोदय। नमस्ते। तत्र तिरोधानः इति शब्दः भवद्भिः कथितमासीत्। तिर्यक् इति शब्देन आगतः एतत् सर्वं वा? तत्र आरुणप्रश्नेपि तत्र तिरोधास्व स्वाहा, तिरोधाभूर्भुवस्व स्वाहा, एतत् तत्रापि प्रयोगं कृतवान् अस्ति। तत्र तिरोधा इति शब्देन भवद्भिः कथितम् अस्ति कन्सील्मेण्ट् इति कथितम् अस्ति। तत्र कन्सील्मेण्ट् इत्याख्ये तत्र अन्यतमः प्रश्नः मम, तत्र कन्सील्मेण्ट् इत्याख्ये तत्र न दृष्टः, केन दृष्टः एतत् सर्वम् इति मम जिज्ञासा वर्तते। सत्यं भो। तिरोधानम् इति शब्दः तिरस् इति अव्ययात् धा इति धातोः आगतः शब्दः। धा धातोः डुधाय् धारणपोषणयोः इत्यस्य लुट् प्रत्ययेन ल्युट् इति एकः प्रत्ययः। तत्र क्वचित् भावार्थेऽपि भवति ल्युट् प्रत्ययः, अधिकरणार्थे करणार्थेऽपि भवत्येव। अतः अत्र तिरोधानम् इत्युक्ते भावार्थे तिरस् इति हिडन् इत्यर्थे। तिरस्कारः, तिरोधानं, तिरोभवनं, सर्वत्र। आविस् इत्यस्य आपोजिट् तिरस्। आविस् आविष्कारः, आविर्भावः, आपोजिट् तिरस्, तिरस्कारः, तिरोभवनं, तिरोगमनम् इति। तथा तिरस् इति अव्ययम्। अस्तु। अवकाशः अस्ति चेत् अपरः प्रश्नः। तर्हि तर्हि दर्शनस्य, एतादृशस्य शैवदर्शनस्य प्रयोजनम् आधिक्येन व्यक्तिगतमेव वा, नो चेत् अस्य सामयिकफलमपि अस्ति वा? इत्युक्ते अधुनातनकाले अपि याः समस्याः मानवान् पीडयन्ति तत्र अपि प्रयोजनं लक्ष्यते वा? किम् एतादृशं चिन्तनम् उचितम् इत्यपि अहं न जाने, किन्तु अयं प्रश्नः अस्ति। अत्र एकम् अहं किञ्चित् वक्तुम् इच्छामि भो। पहल्गांव् अटैक् अभवत्। पहल्गांव् मध्ये केचन आगत्य तत्र जनान् मारितवन्तः। इदानीं प्रश्नः, तेषां चिन्तनं किं? ते किं सैन्टिस्ट् वा? न, ते किञ्चित् तेषामपि तादृशं चिन्तनमासीत्। चिन्तनं यदि सम्यक् न भवति तर्हि समाजे उपद्रवः भवति, कष्टं भवति, दुःखं भवति। एतदेकम् यदि सम्यक् ज्ञायते तर्हि चिन्तनं साधु भवतु, चिन्तनं सुष्ठु भवतु, चिन्तनम् अनुपद्रवकारी भवतु। तादृशं चिन्तनं समाजस्य उपयोगाय भवति। अतः एतस्य किं प्रयोजनम्, अर्थात् सामाजिकं प्रयोजनं किम् इत्युक्ते, समाजे उपद्रवाः मा भूवन्, सर्वेपि सुखिनः सन्तु इति वयं पठामः श्लोकं। परन्तु सर्वे सुखिनः कथं भवन्ति? यदि मम चिन्तनं सम्यक् नास्ति, अहं गत्वा कमपि ठाप् ठाप् इति मैं उड़ा दूंगा इति, तर्हि तत्र सुखं कुत्र? सर्वेपि दुःखिनो भवन्ति। अतः एतद् मम कर्तव्यं, यत् मम चिन्तनं, मम दर्शनं, मम दृष्टिः, मम विचाराः समञ्जसाः भवन्तु इति। अन्यथा क्वाण्टम् फिजिक्स् यदि वयं पश्यामः, कास्मोलजि इति वदन्ति ते, तत्र कास्मोलॉजिकल फिजिक्स मध्येपि यदि एस्ट्रोफिजिक्स मध्ये गच्छामः, तस्य डैरेक्ट प्रयोजनं किम् इत्युक्ते साक्षात् प्रयोजनं नास्ति। तथा मैथमेटिक्स मध्येपि हय्यर् मैथमेटिक्स मध्ये
डैरेक्ट् प्रयोजनं नास्ति, परम्परया प्रयोजनं भवति। एतत् क्रमेण अस्माभिः बोद्धुं शक्यते। महोदय क्षम्यतां, तत्र सम्यक्तया जिज्ञासा समाधानं न भवति। तत्र तिर्यक् शब्दस्य किं कन्सील् क्रियते, किं तत्र हिडन् अस्ति? तत्र माया शिवस्य स्वरूपं तिरोदधाति, that which conceals the true nature of Shiva is Maya. Tirodadhati, tirodhanam. So that is a particular force of Shiva which comes as a layer. तर्हि शिवस्वरूपं न ज्ञायते, अतः आत्मानं जीवं मन्यते इति तत्र वाक्यम्। एतत् केन प्रकारेण एतत् विषयस्य तत्र कन्सील्मेंट अस्ति चेत् तत्र केन प्रकारेण तत्र आविष्कारं कर्तुं योग्यः सिद्धता जायते इति मम प्रश्नः। एवमस्ति भो, एकः निद्राणः निद्रां करोति, सः स्वप्नं पश्यति, आत्मानम् अपरं मन्यते। राजा मन्यते अहं दरिद्रः, भिक्षां याचे इति सः पश्यति। अपरः बहिः यः जागृतः सः पश्यति, वदति एषः किमपि बडबड करोति स्वप्ने, सः स्वप्ने अस्ति। इदानीं स्वरूपं तिरोहितं, कन्सील्ड् अभवत्। सः यदा बहिरागच्छति तर्हि स्वरूपं ज्ञातम्, ओ अहं तु राजा, अहं दरिद्रः नास्मि इति सः जानाति। तथा वयं सर्वे अस्माकं ओरिजिनल रूपं, शिवरूपं, एनर्जी, वी आर ऑल एनर्जी, परन्तु वयं शरीरमिति, मनः इति, इन्द्रियाणि इति, बुद्धिः इति तत्र तत्र वयं लिमिट् कुर्मः। ऑल लिमिटेशन इज जीव इति अरविन्द घोष वदति, काश्मीर शैव दर्शनं वदति। ऑल लिमिटेशन इज जीव इति शंकराचार्याः कथयन्ति। अन्यथा जीवः इज इक्वल टू शिवः इति तेषां स्पष्ट सिद्धान्तः। तत्रापि कृतं ममैवांशो जीवलोके जीवभूतः सनातनः भगवद्गीतासु। करेक्ट। अस्तु, सम्यक् महोदय, धन्यवादाः। धन्यवादः। नमस्कार आचार्य। नमस्कार मैडम। आगम निगम इति पदयोः अर्थं जानन् इच्छामि। हाँ, आगम इति सः ग्रन्थः यत्र शिवः शिव उवाच हे देवी इति आरम्भः भवति। तर्हि शिवः किमपि वदति, पार्वती शृणोति, तर्हि आगमग्रन्थः। परन्तु केचन ग्रन्थाः सन्ति यत्र पार्वती उवाच इति आगच्छति, पार्वती वदति, शिवः शृणोति, तर्हि आगमः निगमः इति। परन्तु अस्माकं वैदिकसम्प्रदाये आगमः इत्युक्ते वेदः, निगमः इत्युक्ते वेदः। तथा काश्मीरशैवदर्शने नास्ति। परन्तु उभयमपि तन्त्रशास्त्रं। धन्यवादः आचार्य। नमस्कारः महोदय। नमो नमः मैडम। नमः महोदय। षड्दर्शनेषु वयं प्रत्यक्षम्, अनुमानम् इत्यादयः प्रमाणानि पठामः। अत्र काश्मीरशैवदर्शने कानि कानि प्रमाणानि मन्यन्ते महोदय, कृपया सूचयतु। तेषां प्रथमप्रमाणम् अनुभवः इति। अस्य विषये चर्चा तन्त्रालोके आगच्छति। अनुभव आधारितं शास्त्रमिति। परन्तु अभिनवगुप्ताचार्याः तन्त्रालोके तत्र तत्र निर्दिष्टवन्तः यत् अशुद्धतत्त्वे किमपि प्रमाणं, शुद्धाशुद्धतत्त्वे किमपि प्रमाणं, शुद्धतत्त्वे किमपि प्रमाणम्, एवं प्रमाणानां स्तरो भवति। अर्थात् अशुद्धतत्त्वे प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः, एतानि प्रमाणानि भवन्ति। परन्तु एतैः प्रमाणैः शुद्धाशुद्धतत्त्वं ज्ञातुं न शक्यते। अतः तत्र एतानि प्रमाणानि न, तत्र पुनः केवलम् अनुमानम्, आगमः इति। शुद्धतत्त्वे आगममात्रं प्रमाणम् इति, परन्तु सर्वत्र अन्तिमप्रमाणम् अनुभवः इति। अस्तु, धन्यवादः महोदय। एवमेव, स्वागतम्। तर्हि यथा भाष्येषु शङ्कराचार्यः, आदिशङ्कराचार्यः साङ्ख्यस्य, न्यायस्य, मीमांसायाः खण्डनं कृतं तत्र तथैव काश्मीरशैवदर्शनस्य अपि खण्डनं कृतं लक्ष्यते वा?
काश्मीरशैवदर्शनं नवम-दशमशतकयोः विकसितं। ततः परमेव आदिशङ्कराचार्यस्य भाष्यादीनां रचनं जातम्। तत्पूर्वमेव अष्टमशतकस्य अन्ते। अतः तदनन्तरमेव आगतम्। अनन्तरं विकासस्य कृते कश्चन कालः अपेक्षितः आसीत्। तावता शङ्कराचार्याः तथा न लक्षितवन्तः। अर्थात् तेषां तादृशं ब्रह्मसूत्र प्रस्थानत्रयभाष्ये यत्र कुत्रापि नाम्ना एतेषां खण्डनं न दृश्यते। उत्तराधिकारिभिः अग्रे विद्यारण्यस्वामिभिः वा अन्येषां मठानां अधिपतिभिः वा खण्डनं कृतं वा? तत्र प्रायः इदम् अद्वैतमेव इति कारणेन अद्वैत अनुसारि इति ते दुर्लक्ष्यं कृतवन्तः। परन्तु प्राब्लं किम् इत्युक्ते उपनिषदाधारेण न प्रतिपादयन्ति, ब्रह्मसूत्राधारेण न प्रतिपादयन्ति। तर्हि अस्माकं तेषाञ्च कलहस्थानमेव न दृश्यते इति। नहीं तो झगड़ने के लिए हम तैयार हैं, मगर मिलता नहीं है। महोदय एकः संशयः अस्ति महोदय। हाँ। भवान् उक्तवान् एतत् शिवसूत्राणि एतत् समस्त आगमानि इत्युक्ते 8-9 शताब्दी मध्ये अस्ति इति उक्तवान् किल महोदय? अतः पूर्वं किमपि अस्ति वा? किम् इत्युक्ते पाकिस्तान् देशे पाणिनि महोदय यदि कालप्रस्तावना कोऽपि कृतवान्, अहं श्रुतवती इति 3rd century 4th BC इत्युक्ते उक्तवान्। काश्मीरप्रदेशे बहु समीपे एव अस्ति किल महोदय? इतः पूर्वं किमपि अस्ति वा इति मम संशयः। कोई नाशनं किमपि कृतवान् इति आधारः किमपि अस्ति वा इति परिशोधना कोऽपि कृतवन्तः इदानीं कोऽपि परिशोधनं कृतवन्तः इति मम संशयः कालविषये। कविराज महोदयः वस्तुतः तन्त्रेषु गोपीनाथ कविराज महोदयः, दक्षिणदेशे महादेवन महोदयः एते कार्यं कृतवन्तः। तत्र तन्त्रशास्त्राणि बहु प्राचीनानि इत्येव। पुनः यथा कुलार्णवतन्त्रं, मेरुतन्त्रं, रुद्रयामलतन्त्रं, भैरवतन्त्रम् एवं तन्त्रग्रन्थाः सन्ति। तानि तन्त्राणि केचन वदन्ति वेदेभ्यः अपि प्राचीनानि इति। एतत् वैदिकाः न स्वीकुर्वन्ति। अतः सः कलहः अस्ति यत् ते वदन्ति तन्त्राणि प्राचीनानि तदनन्तरं वेदाः इति। एते वदन्ति न वेदा एव प्रथमग्रन्थाः, तन्त्राणि अनन्तरम् आगतानि इति। अतः ते वदन्ति भवन्तः रिकार्ड् न कृतवन्तः, अस्माकं तु आसीदेव इति। अतः अष्टमशतके ग्रन्थः आगतः, परन्तु तस्य मूलं प्राचीनकाले आसीत्। अस्तु। Then actually maybe we should talk about the time, the Prachina. Yes, ma'am. There is all. We have to, whenever we are talking about Shiva Sutrani or whatever, we should actually mention the dates and whatever little literature available. Maybe we should speak about that in all of our meetings. Actually, with regards to Shiva Sutra and other texts, you have very clear mention of the date. But the source, like Vijnana Bhairava, Kala Tantra, etc. So the source Tantra is not dated. That is the problem. We should actually, maybe some should do the research, proper research, more research. You do it, ma'am. You do it and you be the pioneer. I maybe by God's grace, if I can. You are from Kerala, ma'am? No. You are from which place? Hyderabad. Yes. So you study and you produce a wonderful theory on this. So that will be real contribution to the existing literature on this subject. Yes, Mahodaya. That will be highly welcomed. Mahodaya. So bhavatam sarveshamupi dhanyavadan. धन्यवाद. यतः अद्य इतोपि एकः क्लास् अस्ति इम्मीडियेट्लि, अतः अहम् इदानीम् आपृच्छे भवतां स्वाध्यायः विकसतु, सफलो भवतु, अग्रेपि भवताम् अस्मिन् स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम् इति वदन् अहमत्र
तिरोभावयामि आत्मानं शान्तिमन्त्रेण सभामिमां समापयामः। श्वः सकाले सर्वे उपस्थिताः भवन्तु इति सर्वान् प्रार्थये। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमस्ते, धन्यवादः। श्वः 11:00 मिलामः। अस्तु, धन्यवादः।